देभ्यो देवेभ्यो नमः। सर्वाभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। एतद् कर्म प्रधान देवता सङ्गताय सवाहन सपरिवाराय श्रीराधाकृष्णाभ्यां नमः। श्रीसुमुखश्चैकदन्तश्च कपिलो गजकर्णकालम्बोदरस्य विकटो विघ्ननाशो विनायका ब्रह्मकेतरगणाध्यक्षो भालचन्द्रो गजाननः। द्वादशैतानि नामानि जपति शृणुयादेवी विद्यारम्भे भोजने च प्रवेशे निर्गमे तथा सङ्ग्रामे शङ्करश्चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभिसिद्ध्यार्थसिद्ध्यर्थं पूजितो या सुरासुरे सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोऽस्तुते। सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलं येषां हृदयस्थो भगवान्। मङ्गलाय तनो हरि तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव। लक्ष्मीपदे ते कृतिकं स्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः येषां देव।